समेत सुब्रह्मण्येश्वर स्वामिने नमः। स्नानं समर्पयामि। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। ओं वस्त्रम् अभिवस्त्राः सुवसनान्यरुषाभिधेनो सुभुगाः पूजमानः अभिचन्द्राभर्तवेनो हिरण्याभिषश्वाः दधिनो देवसोम श्रीवल्लीदेवसेनः समेत सुब्रह्मण्येश्वर स्वामिने नमः। वस्त्रार्थं पुष्पाक्षतां समर्पयामि। यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तातु आयुष्यमग्रिजं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। वल्लीदेवसेनः समेत सुब्रह्मण्येश्वर स्वामिने नमः। यज्ञोपवीतार्थं पुष्पाक्षतां समर्पयामि। श्रीगन्धां धारयामि। हरिद्रा कुङ्कुम विलेपनं समर्पयामि। अथ पुष्पैः संपूजयामि। మమ అందరూ కూడా స్కందాయ నమః శరవణ భవాయ నమః అనుకుంటూ నమస్కారం చేసుకోండి. ఓం స్కందాయ నమః, ఓం గుహాయ నమః, ఓం షణ్ముఖాయ నమః, ఓం ఫాలనేత్రసుతాయ నమః, ఓం ప్రభవే నమః, ఓం పింగళాయ నమః, ఓం కృత్తికాసూనవే నమః, ఓం శిఖివాహనాయ నమః, ఓం ద్విషద్భుజాయ నమః, ఓం ద్విషన్నేత్రాయ నమః, ఓం శక్తిధరాయ నమః, ఓం విశిదాశప్రభంజనాయ నమః, ఓం तारकासुरसंहारिणे नमः, वं रक्षोबलविवर्धनाय नमः, वं मत्ताय नमः, वं प्रमत्ताय नमः, वं उन्मत्ताय नमः, वं सुरसैन्यसुरक्षकाय नमः, वं देवसेनापतये नमः, वं प्राज्ञाय नमः, वं कृपालवे नमः, वं भक्तवत्सलाय नमः, वं उमासुताय नमः, वं शक्तिधराय नमः, वं कुमाराय नमः, वं क्रौञ्चधारणाय नमः, वं सेनान्ये नमः, वं अग्निजन्मने नमः, वं विशाखाय नमः, वं शङ्करात्मजाय नमः, वं शिवस्वामिने नमः, वं गणस्वामिने नमः, वं सर्वस्वामिने नमः, वं सनातनाय नमः, वं अनन्तशक्तये नमः, वं अक्षोभ्याय नमः, वं पार्वतीप्रियनन्दनाय नमः, वं गङ्गासुताय नमः, वं शरोद्भूताय नमः, वं आहुताय नमः, वं पावकात्मजाय नमः, वं जृम्भाय नमः, वं रजृम्भाय नमः, वं उजृम्भाय नमः, वं कमलासनसंस्तुताय नमः, वं एकवर्णाय नमः, वं द्विवर्णाय नमः, वं त्रिवर्णाय नमः, वं सुमनोहराय नमः, वं चतुर्वर्णाय नमः, वं पञ्चवर्णाय नमः, वं प्रजापतये नमः, वं अहर्पतये नमः, वं अग्निगर्भाय नमः, वं शमीगर्भाय नमः, वं विश्वरेतसे नमः, वं सुरारिघ्ने नमः, वं हरिद्वर्णाय नमः, वं शुभकराय नमः, वं वटवे नमः, वं वटवेशधृते नमः, वं पूष्णे नमः, वं गभस्तये नमः, वं गहनाय नमः, वं चन्द्रवर्णाय नमः, वं कलाधराय नमः, वं माजाधराय नमः, वं महामायिने नमः, वं कैवल्याय नमः, वं शङ्करात्मजाय नमः, वं विश्वयोनये नमः, वं अमेयात्मने नमः, वं तेजोनिधये नमः, वं अनामजाय नमः, वं परमेष्टिने नमः, वं परब्रह्मणे नमः, वं वेदगर्भाय नमः, वं विराट्सुताय नमः, वं पुलिन्दकन्याभर्त्रे नमः, वं महासारस्वतामृताय नमः, वं अश्रिताखिलदात्रे नमः, वं चोरघ्नाय नमः, वं रोगनाशनाय नमः, वं अनन्तमूर्तये नमः, वं आनन्दाय नमः, वं शिखण्डीकृतकेतनाय नमः, वं डम्बाय नमः, वं परमडम्बाय नमः, वं महाडम्बाय नमः, वं वृषाकपजे नमः, वं कारणोत्पाददेहाय नमः, वं कारणातीतविग्रहाय नमः, वं अनीश्वराय नमः, वं अमृताय नमः, वं प्राणाय नमः, वं प्राणायामपरायणाय नमः, वं विरुद्धहन्त्रे नमः, वं वीरघ्नाय नमः, वं रक्तास्याय नमः, वं श्यामकन्दराय नमः, वं सुब्रह्मण्याय नमः, वं गुहाय नमः, वं प्रीताय नमः, वं ब्रह्मण्याय नमः, वं ब्राह्मणप्रियाय नमः, वं वंशवृद्धिकराय नमः, वं वेदवेद्याय नमः, वं अक्षयफलप्रदाय नमः, वं श्री वल्लीदेवसेनः समेत सुब्रह्मण्येश्वर स्वामिने नमः। नानाविध परिमलपत्रपुष्पाक्षतपूजां समर्पयामि। धूपमाघ्रापयामि। ॐ वनस्पत्यर्थवेदविन्दे नानागन्धैर्वः आघ्रेयस्तरवदेवानां धूपोऽयं प्रतिगृह्यतां धूरधूरधूरवल्लं धूरपतञ्जोऽस्मान् धूर्वतितं धूर्वजं वजं धूर्वामः। वल्लीदेवसेनः समेत सुब्रह्मण्येश्वर स्वामिने नमः। परिमलधूपमाघ्रापयामि। ॐ वनस्पत्यर्थवेदविन्दैर्नानागन्धैः सुसंयुतः आघ्रेयस्तरवदेवानां धूपोऽयं प्रतिगृह्यतां श्री वल्लीदेवसेनः
दीपं दर्शयामि ॐ उद्दीप्य स्मजातवेदोपघ्नन्निरुतिं मम अशोकस्य मह्यमावह जीवनं च दिशो दिशा पाद्यमेकार्ति संयुक्तं वह्निना योजितं प्रियं गृहाणमङ्गलं दीपं त्रैलोक्यतिमिरावह भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकाद्धोरा दिव्यज्योतिर्नमोऽस्तु ते वल्लीदेवसेना समेत सुब्रह्मण्येश्वर स्वामिने नमः दीपं दर्शयामि धूपदीपानन्तरम् आचमनीयं समर्पयामि नैवेद्यम् ॐ लिघृष्टैरसमाजुतैः कालैर्हृत्तमापन्नैः इन्द्राजाजिसहस्रजगो अग्निर्विभ्रार्ष्यवसनः वायुश्वेतसिकदृकः संवत्सरो विशोवर्णैः नित्यास्तेन सुरास्तव सुब्रह्मण्योगं सुब्रह्मण्योगं सुब्रह्मण्यों सम्राजं च विराजं च श्रीर्याजनो गृहे लक्ष्मीराष्ट्रस्य जामुखे तजामासगं सृजामसि मानो हि गुंसिः जातवेदो गावस्त्वं पुरुषं जगतो अभिद्धदग्नागहि श्रिया मा परिपादया ॐ हिरण्यपात्रं मधोः पूर्णं दधाति मधव्योधानीति एकधा ब्रह्मण उपहरति एकथैव यजमान आयुस्तेजो दधाति सम्राजं च विराजं च श्रीर्याजनो गृहे लक्ष्मीराष्ट्रस्य जामुखे तजामासगं सृजामसि श्रीवल्लीदेवसेना समेत सुब्रह्मण्येश्वरस्वामिने नमः आनन्दकोलाहलमङ्गलदिव्यनीराजनं सन्दर्शयामि नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि नमस्करोमि विट्रवेल् मुरुगनकु हरो हर शक्तिवेल् मुरुगनकु हरो हर ज्ञानवेल् मुरुगनकु हरो हर राजाधिराजाय प्रसंहसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरोम् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयातु श्रीवल्लीदेवसेना समेत सुब्रह्मण्येश्वरस्वामिने नमः दिव्यपादारविन्दयोः वेदोक्त दिव्यसुवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि प्रदक्षिणम् अंदर प्रदक्षिणं చేసుకోండి यानि कानि च पापानि च नमान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देवा शरणागतवत्सलः అందరూ చెప్పండి అన్యథ శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్షో సురేశ్వర మంత్రహీనం క్రియాహీనం భక్తిహీనం గుహేశ్వర యత్పూజితం మయా దేవ పరిపూర్ణం तदस्तुते अनेन ध्यान आवाहनादि प्रातःकाल यथाशक्ति पंचामृताभिषेचनेन अष्टोत्तरपूजनेन भगवान् सर्वात्मकः सर्वं श्री वल्लीदेवसेनः समेत सुब्रह्मण्येश्वर स्वामी सुप्रीतः सुप्रसन्नो वरदो भवन्तु सुब्रह्मण्येश्वर चरणारविन्दार्पणमस्तु।